ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमञ्जवभूतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इष शिवतमा शिवं बभूवते धनुः शिवाशरुव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनुरघोरापापकाशिनी तया नः तनुवाशन्दमया गिरिशन्ताभिशाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाम् गिरिक्रताम् कुरु माहि गुंसीः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगद यक्ष्मगुम् सुमना असत् अध्यवोचदधि वक्ता प्रथमो दैव्योऽभिषक अहीदुश्च सर्वाञ्जम् भयम् सर्वाश्च यातु धान्यः असौ यत्ताम्रो अरुण उत बभ्रस्व मङ्गलः ये क्षेमागुम् रुद्रा अभितो दिक्ष्वश्रिताः सहस्रशो वै गुम्भेदयीमहे असौ योऽवसर्पतिनीलग्रीवो विलोषितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूताभिसदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहम् देभ्यो करम् नमः रमम् च धन्वनस्त्वमुभयोरार्चिजोर्जाम् याश्च ते हस्त इषवः पदाता भगवो वप अवतस्य धनस्त्वगुम् सहस्राक्षशते सुधे निषीर्यशल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नत्येष व आपुरस्य निषङ्गतिः याते हेतिर्मीढुष्टमहत्ते बभूवते धनुः तयास्मान् विश्वतत्त्वमयक्ष्मया परिद्भुज नमस्ते अस्त्वायुधाया नाततताय धृष्णवे कुभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् वृणत्व विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिपाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः